शत्रूनिति शत्रून् अमित्रः वृत्रः वृत्रः मित्रः मित्रः वृत्रः दस्युः दस्युः वृत्रः मित्रः मित्रः वृत्रः दस्युः अमित्रहेत्यामित्रः वृत्रः दस्युः दस्युः वृत्रः वृत्रः दस्युः च दस्युः वृत्रः वृत्रः दस्युः च वृत्रहेति वृत्रः दस्युः च दस्युः दस्युः च विश्वा विश्वा च दस्युः दस्युः च विश्वा दस्युहेति दस्युः च विश्वा विश्वा च विश्वावसूनि वसूनि विश्वा च विश्वावसूनि विश्वावसूनि वसूनि विश्वा विश्वावसून्याभार भरावसूनि विश्वा विश्वावसून्याभार वसून्याभार भरावसूनि वसून्याभारात्मन्तं भरावसूनि वसून्याभारात्मम् आभार भरात्मन्तं भार भरात्मन्नो ओनस्त्वं भार भरात्मन्नाः त्वन्नो ओनस्त्वन्तन्नाः न इति नः त्वं हि त्वं हिमन्यो मन्यो हि त्वं हिमन्यो हिमन्यो मन्यो हि हिमन्यो अभिभूत्योजा अभिभूत्योजा मन्यो हि हिमन्यो अभिभूत्योजाः मन्यो अभिभूत्योजा अभिभूत्योजा मन्यो मन्यो अभिभूत्योजा स्वयम्भू स्वायम्भूरभिभूत्योजा मन्यो मन्यो अभिभूत्योजा स्वयम्भूः मन्यो इति मन्यो अभिभूत्योजा स्वयम्भू स्वायम्भूरभिभूत्योजा अभिभूत्योजा स्वयम्भूर्भामो भामस्वयम्भूरभिभूत्योजा अभिभूत्योजा स्वयम्भूर्भामः अभिभूत्योजा इत्यभिभूति ओजाः स्वयम्भूर्भामो भामस्वयम्भू स्वायम्भूर्भामो अभिमातिशाहो अभिमातिसहो भामस्वयम्भू स्वायम्भूर्भामो अभिमातिशाहः स्वयम्भूरिति स्वयम्भूः भामो अभिमातिशाहो अभिमातिसहो भामो भामो अभिमातिशाहः अभिमातिसः इत्याभिमातिसः विश्वचर्षणिः सहोरिः सह आवान् सह आवान् सहोरिर्विश्वचर्षणिर्विश्वचर्षणिः सहोरिः सह आवान् विश्वचर्षणिरिति विश्वचर्षणिः सहोरिः सह आवान् सहोरिः सह आवानस्मास्वस्मासु सह आवान् सहोरिः सह आवानस्मासु सह आवानस्मास्वस्मासु सह आवानस्मास्वोज ओजोस्मासु सह आवानस्मास्वोजाः अस्मास्वोज ओजोस्मास्वस्मास्वोजः प्रतानासु प्रतानास्वोजोस्मास्वस्मास्वोजः प्रतानासु ओजः प्रतानासु प्रतानास्वोज ओजः प्रतानासु धेहि धेहि प्रतानास्वोज ओजः प्रतानासु धेहि प्रतानासु धेहि धेहि प्रतानासु प्रतानासु धेहि धेहीति धेहि अभागः सन् सन्नाभागो अभागः सन्नपापसन्नाभागो अभागः सन्नपा सन्नपापसन् सन्नपपरे एतः परेतोपसन् सन्नपपरे एतः अपपरे एतः परेतोपापपरे एतो अस्म्यस्मि परेतोपापपरे एतो अस्मि परे एतो अस्म्यस्मि परे एतः परे एतो अस्मि तव तव अस्मि परे एतः परे एतो अस्मि तव परे एत इति परा इतः अस्मि तव तव अस्म्यस्मि तव क्रत्वा क्रत्वा तव अस्म्यस्मि तव क्रत्वा तव क्रत्वा क्रत्वा तव तव क्रत्वा आतविषस्यातविषस्य क्रत्वा तव तव क्रत्वा आतविषस्य क्रत्वा आतविषस्यातविषस्य क्रत्वा क्रत्वा आतविषस्य प्रचेतः प्रचेतस्तविषस्य क्रत्वा क्रत्वा आतविषस्य प्रचेतः तविषस्य प्रचेतः प्रचेतस्तविषस्यातविषस्य प्रचेतः प्रचेत इति प्रचेतः तन्त्वा आत्वा तन्तन्त्वा आमन्यो मन्यो त्वा तन्तन्त्वा आमन्यो त्वामन्यो मन्यो त्वा त्वामन्यो अक्रतुरक्रतुर्मन्यो त्वा त्वामन्यो अक्रतुः मन्यो अक्रतुरक्रतुर्मन्यो मन्यो अक्रतुर्जिहीळ जिहीळाक्रतुर्मन्यो मन्यो अक्रतुर्जिहीळ मन्यो इति मन्यो अक्रतुर्जिहीळ जिहीळाक्रतुरक्रतुर्जिहीळाहमहम् जिहीळाक्रतुरक्रतुर्जिहीळाहम् जिहीळाहमहम् जिहीळ जिहीळाहम् स्वा स्वाहम् जिहीळ जिहीळाहम् स्वा अहम् स्वा स्वाहमहम् स्वातनोस्तनो स्वाहमहम् स्वातनोः स्वातनोस्तनो स्वा स्वातनोर्बालदेयाय बलदेयाय तनो स्वा स्वातनोर्बालदेयाय तनोर्बालदेयाय बलदेयाय तनोस्तनोर्बालदेयाय मामा बलदेयाय तनोस्तनोर्बालदेयाय मा
बलदेयाय मामा बलदेयाय बलदेयाय मेहि ह्यामा बलदेयाय बलदेयाय मेहि बलदेयायेति बलदेयाय मेहि ह्यामा मेहि एहि इहीति इहि अयन्ते तेयमयन्ते अस्म्यस्मितेयमयन्ते अस्मि ते अस्म्यस्मिते ते अस्म्युपोपा अस्मिते ते अस्म्युपा अस्म्युपोपा अस्म्यस्म्युपा मामोपा अस्म्यस्म्युपामा उपा मामोपोपमेहि ह्यामोपोपमेहि मेहि ह्यामा मे ह्यर्वाङ्गर्वाङ्गि ह्यामा मे ह्यर्वाङ् एहि इह्यर्वाङ्गर्वाङ्गिः ह्यर्वाङ् प्रातीचीनः प्रातीचीनो ओर्वाङ्गिः ह्यर्वाङ् प्रातीचीनः अर्वाङ् प्रातीचीनः प्रातीचीनो ओर्वाङ्गर्वाङ् प्रातीचीनः साहुरे सहुरे प्रतीचीनो ओर्वाङ्गर्वाङ् प्रातीचीनः साहुरे प्रतीचीनः साहुरे सहुरे प्रतीचीनः प्रातीचीनः साहुरे विश्वधायो विश्वधायः सहुरे प्रतीचीनः प्रातीचीनः साहुरे विश्वधायः सहुरे विश्वधायो विश्वधायः सहुरे सहुरे विश्वधायः विश्वधाय इति विश्वधायः मन्यो वज्रिन्वज्रिन्मन्यो मन्यो वज्रिन्नभ्या अभिवज्रिन्मन्यो मन्यो वज्रिन्नभि मन्यो इति मन्यो वज्रिन्नभ्या अभिवज्रिन्वज्रिन्नभिमाम् मामभिवज्रिन्वज्रिन्नभिमाम् अभिमाम् मामभ्या अभिमामावावृत्स्वा मामभ्या अभिमामावावृत्स्व मामावावृत्स्ववृत्स्वा माम् मामावावृत्स्वहना आवहना आववृत्स्वा माम् मामावावृत्स्वहना आवावृत्स्व ववृत्स्वहना आवहना आववृत्स्ववृत्स्वहना आवदस्योन्दस्योन्हना आववृत्स्ववृत्स्वहना आवदस्योन् हना आवदस्योन्दस्योन्हना आवहना आवदस्योङ्कृतोतदस्योन्हना आवहना आवदस्योङ्कृता दस्योङ्कृतोतदस्योन्दस्योङ्कृतबोधिबोध्युतदस्योन्दस्योङ्कृतबोधि उतबोधिबोध्युतोतबोध्यापेरापेर्बोध्युतोतबोध्यापेः बोध्यापेरापेर्बोधिबोध्यापेः आपेरित्यापेः अभिप्रप्राभ्या अभिप्रेहि प्राभ्या अभिप्रेहि प्रेहि इहि प्रप्रेहि दक्षिणतो दक्षिणत इहि प्रप्रेहि दक्षिणतः इहि दक्षिणतो दक्षिणत इहि दक्षिणतो भाव भव दक्षिणत इहि दक्षिणतो भाव दक्षिणतो भाव भव दक्षिणतो दक्षिणतो भावा मे भव दक्षिणतो दक्षिणतो भावा मे भवामे मे भव भवामे धाधा मे भव भवामे धा मेधाधा मे मेधा आवृत्राणि वृत्राण्यधा मे मेधा आवृत्राणि अधा आवृत्राणि वृत्राण्यधाधा आवृत्राणि जङ्घनाव जङ्घनाव वृत्राण्यधाधा आवृत्राणि जङ्घनाव वृत्राणि जङ्घनाव जङ्घनाव वृत्राणि वृत्राणि जङ्घनाव भूरि भूरि जङ्घनाव वृत्राणि वृत्राणि जङ्घनाव भूरि जङ्घनाव भूरि भूरि जङ्घनाव जङ्घनाव भूरि भूरीति भूरि जुहोमि ते जुहोमि जुहोमि ते धरुणम् धरुणम् ते जुहोमि जुहोमि ते धरुणम् धरुणम् ते धरुणम् मध्वो मध्वो धरुणम् ते धरुणम् मध्वाः धरुणम् मध्वो मध्वो धरुणम् धरुणम् मध्वो अग्रमग्रम् मध्वो धरुणम् धरुणम् मध्वो अग्रम् मध्वो अग्रमग्रम् मध्वो मध्वो अग्रामुभा उभावग्रम् मध्वो मध्वो अग्रामुभौ अग्रामुभा उभावग्रमग्रामुभा उपांशुपांशुभावग्रमग्रामुभा उपांशु उपा उपांशुपांशुभा उभा उपांशु प्राथमा प्राथमोपांशुभा उभा उपांशु प्राथमा उपांशु प्राथमा प्राथमोपांशुपांशु प्राथमा पिबाव पिबाव प्रथमोपांशुपांशु प्राथमा पिबाव उपांश्वित्युपा अंशु प्रथमा पिबाव पिबाव प्रथमा प्राथमा पिबाव पिबावेति पिबाव।